ज्ञानाञ्जनशलाकया चक्षुर्मीलितं येन तस्मै श्री सद्गुरवे नमः। अखण्डमण्डलाकारं व्याप्तं येन चराचरं तत्पदं दर्शितं येन तस्मै श्री सद्गुरवे नमः। शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। ॐ आधारशक्तिकमलासनाय नमः। ॐ अनन्तासनाय नमः। ॐ विमलासनाय नमः। ॐ कमलासनाय नमः। ॐ पद्मासनाय नमः। ॐ पृथ्व्या त्वया धृता लोका देवी त्वं विष्णुनाथधृता त्वं च धारयामहं नित्यं पवित्रं कुरुचानम् ॐ रहस्राय फट्। ॐ ऐं ह्रीं श्रीं ऐं क्लीं सौः हंसस्य वः स्वरूपनिरूपणहेतवे श्री परमगुरवे नमः। ॐ श्री सदानन्दनाथ श्रीपादुकां पूजयामि नमः। ॐ ऐं ह्रीं श्रीं क्लीं सौः हंसस्य वः स्वरूपनिरूपणहेतवे परमगुरवे नमः। ॐ पूर्णानन्दनाथ श्रीपादुकां पूजयामि नमः। ॐ ऐं ह्रीं श्रीं ऐं क्लीं सौः हंसस्य वः स्वरूपनिरूपणहेतवे श्री परमगुरवे नमः। श्री ओंकारानन्दनाथ श्रीपादुकां पूजयामि नमः। ॐ गुं गुरुभ्यो नमः। ॐ गं गणपतये नमः। ॐ वास्तुपुरुषाय नमः। ॐ वास्त्वधीशाय ब्रह्मणे नमः। ॐ रक्तद्वादशशक्तियुक्ताय द्वेपनादाय नमः। अस्मिन् क्षेत्रे द्वेपनादा निर्विघ्नं सिद्धिहेतवे श्री सद्गुरुपादुका पूजार्थम् अनुज्ञां दातुमर्हसि। ॐ अपसर्पन्तु ते भूता ये भूता भुवि संस्थिता ये भूता विघ्नकर्तारः ते नश्यन्तु शिवाज्ञया ते नश्यन्तु शिवाज्ञया ते नश्यन्तु शिवाज्ञया। ॐ अच्युताय नमः। ॐ अनन्ताय नमः। ॐ गोविन्दाय नमः। ॐ भूः ॐ भुवः ॐ सुवः ॐ महः ॐ जनः ॐ तपः योगं सत्यं ॐ तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ आपो ज्योतिर्समृतं ब्रह्म भूर्भुवस्सुवरों भूर्भुवस्सुवरों। ॐ मम उपात्त समस्त दुर्दक्षयद्वारा श्री परमेश्वर प्रीत्यर्थं श्री सद्गुरु देवता पूजा प्रीत्यर्थं अनुग्रह सिद्ध्यर्थं प्रसाद सिद्ध्यर्थं च उद्देश्य श्री सद्गुरु पादुका पूजाम् अहं करिष्ये। ॐ सद्गुरुमूर्तिम् अस्मिन् पादुके आवाहयामि नमः। आवाहितो भव स्थापितो भव सन्निधापितो भव सन्निरुद्धो भव सुम्मीकृतो भव अवकुण्ठितो भव प्रार्थितो भव प्रार्थनानां समर्पयामि नमः। स्वागतं जनक कुशलं पितः स्वागतमस्तु सुस्वागतमस्तु। अस्मिन् गुरुपादुके सुखी भव स्थिरो भव वरदो भव सुप्रसन्नो भव सन्तुष्टो भवतु। श्री सद्गुरुमूर्तेः आसनं समर्पयामि नमः। भगवान् तव पादारविन्दयोः पाद्यं समर्पयामि नमः। आर्घ्यं समर्पयामि नमः। आचमनीयं समर्पयामि नमः। मधुपर्कं समर्पयामि नमः। मधुपर्कानन्तरं पुनराचमनीयं समर्पयामि नमः। स्नपयामि। ॐ ह्रीं श्रीं हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं
लक्ष्मीं जातवेदो म आवह ताम् आवाह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्देयं गामस्वं पुरुषानहम् अश्वपूर्वां रथमध्यां हस्तिनाथप्रबोधिनीं श्रियं देवीमुपह्वये श्रीर्महादेवी दुष्यतां कांसास्मितां हिरण्यप्राकाराम् आर्द्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णिं तामिपाह्वये श्रियौ चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मनेमीं शरणमहं प्रपद्ये अलक्ष्मीर्मे नश्यतां त्वां वृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोदबिल्वः तस्य फलानि तपसानुदन्तु मायान्तरायश्च बाह्यः लक्ष्मीः उपैतु मां देवसखः कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमृद्धिं ददातु मे क्षुत्पिपासामलां ज्येष्ठामलक्ष्मीं नाशयाम्यहम् अभूतिमसमृद्धं च सर्वानिर्नुत मे गृहातु गन्धद्वारां दुराधर्षां नित्यपुष्टां करीषिणीम् ईश्वरीगां सर्वभूतानां तामिपाह्वये श्रियौ मनसः कामभागोतिं वाचः सत्यमसीमहे पशूनां रूपं मन्नस्य मयि श्रेयतां यशः कथमेन प्रजाभूता मयि सम्भव कथम श्रियं वासय मे कुले मातरं पद्ममालिनीम् अपसृज्यन्तु सिग्धानि चिक्लेत वसमे गृहे निज देवीं मातरं श्रियं वासय मे कुले आर्द्रां पुष्करिणीं पुष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो मावह आर्द्रां यः करिणीं यष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो मावह ताम् आवाह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्मयो प्रभूतं गावो दास्योऽस्यान् विन्देयं पुरुषानहम् ॐ महालक्ष्मै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात् ॐ नारायणाय विद्महे पुष्पबाणाय धीमहि तन्नो अनङ्गः प्रचोदयात् ॐ क्लीं कामदेवाय विद्महे पुष्पमानाय धीमहि तन्नो अनङ्गः प्रचोदयात् ॐ स्नानान्तरम् आचमनीयं समर्पयामि नमः वस्त्रार्थं पुष्पाणि पूजयामि उत्तरीयार्थं पुष्पाणि पूजयामि उपवीतार्थं पुष्पाणि पूजयामि अलङ्करणार्थं पुष्पाणि पूजयामि आभरणार्थं पुष्पाणि पूजयामि गन्धं धारयामि नमः पुष्पाणि पूजयामि नमः ॐ ह्रीं श्रीं सद्गुरुमूर्तये नमः ॐ ह्रीं श्रीं सद्गुरुमूर्तये नमः ॐ ह्रीं श्रीं सद्गुरुमूर्तये नमः ॐ ह्रीं श्रीं आनन्दवपुषे नमः ॐ ह्रीं श्रीं आचार्याय नमः ॐ ह्रीं श्रीं आदिमध्यान्तरहिताय नमः ॐ ह्रीं श्रीं दयानिधये नमः ॐ ह्रीं श्रीं सत्यज्ञानानन्दरूपाय नमः ॐ ह्रीं श्रीं सदाचाराय नमः ॐ ह्रीं श्रीं योगयोनये नमः ॐ ह्रीं श्रीं
प्रज्ञानघनाय नमः ॐ ह्रीं श्रीं पञ्चकोशविलक्षणाय नमः ॐ ह्रीं श्रीं कोटिगन्धर्वसुन्दराय नमः ॐ ह्रीं श्रीं कृपावीक्षणाय नमः ॐ ह्रीं श्रीं अतनवे नमः ॐ ह्रीं श्रीं आनन्दाय नमः ॐ ह्रीं श्रीं अजाय नमः ॐ ह्रीं श्रीं इच्छानिच्छप्रहिताय नमः ॐ ह्रीं श्रीं अभोक्त्रे नमः ॐ ह्रीं श्रीं अध्वन्दाय नमः ॐ ह्रीं श्रीं अचिन्त्याय नमः ॐ ह्रीं श्रीं गुणत्रयविवर्जिताय नमः ॐ ह्रीं श्रीं ज्ञातृज्ञानाध्येयसाक्षिणे नमः ॐ ह्रीं श्रीं निरञ्जनाय नमः ॐ ह्रीं श्रीं नित्यबुद्धाय नमः ॐ ह्रीं श्रीं अग्रगण्याय नमः ॐ ह्रीं श्रीं अक्षराय नमः ॐ ह्रीं श्रीं उदासीनाय नमः ॐ ह्रीं श्रीं अमलाय नमः ॐ ह्रीं श्रीं ज्ञानदेशिकाय नमः ॐ ह्रीं श्रीं तत्त्वमस्यादि व्याख्यार्थलक्ष्याय नमः ॐ ह्रीं श्रीं निष्कल्मषाय नमः ॐ ह्रीं श्रीं तारकाय नमः ॐ ह्रीं श्रीं तत्त्वबोधकाय नमः ॐ ह्रीं श्रीं नित्यशुद्धाय नमः ॐ ह्रीं श्रीं नित्यमुक्ताय नमः ॐ ह्रीं श्रीं ज्ञानलिङ्गाय नमः ॐ ह्रीं श्रीं स्वयं प्रकाशाय नमः ॐ ह्रीं श्रीं जन्म जरा मृत्युनिवारकाय नमः ॐ ह्रीं श्रीं निर्लेपाय नमः ॐ ह्रीं श्रीं अद्भुतचारित्राय नमः ॐ ह्रीं श्रीं अद्वेष्ट्रे नमः ॐ ह्रीं श्रीं ऊर्ध्वरेतसे नमः ॐ ह्रीं श्रीं सदसद्रहिताय नमः ॐ ह्रीं श्रीं साधुगम्याय नमः ॐ ह्रीं श्रीं सर्वात्मने नमः ॐ ह्रीं श्रीं शान्ताय नमः ॐ ह्रीं